వాళ్ళు భరత్మాల ప్రాజెక్టు ईशान्य प्रदक्षिणा कावेर्यो मध्य प्रदेशे शिवालये त्रिकूटाचल क्षेत्रे त्रिकोणेश्वर स्वामी देवता ब्राह्मण हरिहर गुरुचरण सन्निधो सजमान्यजमानस्य पुलुगुणोल गोत्रोद्भवस्य नारा चंद्रबाबु नायडु धर्मपत्न्याः यजमानस्य रेवती नक्षत्रस्य मेन राशौ जातायाः धर्मपत्न्याः भुवनेश्वरी नामदेवत्याः यजमानस्य उत्तराषाढा नक्षत्रे मकर राशौ जातायाः साकुटुम्बान् यजमानस्य कुमारस्य लोकेश नामधेयस्य यजमानस्य भरणी नक्षत्रे मेष राशौ जातायाः साकुटुम्बानां यजमानस्य धर्मपत्न्याः ब्रह्मणी नामदेवत्याः यजमानस्य पूर्वाषाढा नक्षत्रे धनुर्राशौ जातायाः यजमानस्य देवांश नामधेयस्य रेवती नक्षत्रे मेन राशौ जातायाः साकुटुम्बानां सर्वेषाम् अशेष भक्तजनानां सहकुटुम्बानां क्षेमस्थैर्यविर्भायुरारोग्य ऐश्वर्याब्चन्द्रदाशक्ति षोडशोपचार पूजाञ्च करिष्यामः। भवे भवे नाति भवे भव समान् भवाय नमः। घोरेभ्यो घोरेभ्यो घोरेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा मे सदाशिवो ॐ अघोरेभ्यो घोरेभ्यो स्वजातवेदो भक्तन्यर्दं मम अशोकस्तव क्षमावह जीवनं च दिशो दिशा दीपार्तिं समर्पयामि इति नमस्करोमि। हर नमः पार्वतीपतये हर हर महादेव। ॐ धाता पुरस्ताद्यमुदा जहार त्वमेवं विद्वान् अमृतः भवते ईशानः सर्वविद्यानामेश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा मे सदाशिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये नमिकापतये उमापतये नमो नमः। यो वेदादोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिनीलस्य परस्य महेश्वरः। त्रिकोणेश्वर स्वादेवता परिपूर्ण अनुग्रह प्रसाद सस्मिन् राष्ट्रेष्टानां दिग्विजय सिद्ध्यर्थं मनोभीष्टर्थं राष्ट्र दिग्विजयाभिवृद्ध्यर्थं मनोभीष्ट प्रसिद्धिरस्तु। शिशु संपद पशु संपद सर्व संपद अनुग्रह प्रसाद सिद्धिरस्तु। वृक्षेभ्यो नमो नमः वृक्षेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो नमो नमः वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेश नमो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः शेभ्यो नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय ताराय शेभ्यो हरिकेशेभ्यो नमस्ताराय शेभ्य इति हरि केशेभ्यः
नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमो ताराय नमो नमस्ताराय ताराय नमः शंभवे शंभवे नमस्ताराय ताराय नमः शंभवे नमः शंभवे शंभवे नमो नमः शंभवे च शंभवे नमो नमः शंभवे च शंभवे च शंभवे शंभवे च मयो भवे च शंभवे शंभवे च मयो भवे शंभव इति शंभवे चमयो भवे मयो भवे च चमयो भवे च चमयो भवे च चमयो भवे च मयो भवे च चमयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शंकराय शंकराय नमश्च च नमः शंकराय कराय शंकराय नमो नमः शंकराय च शंकराय नमो नमः शंकराय च शंकराय च शंकराय शंकराय च मयस्कराय मयस्कराय च शंकराय शंकराय च मयस्कराय शंकराय ते शंकराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्कराय ते मयः कराय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतराय शिवा तराय भवा आदित्याय इव तेजो भवा विष्णुरिव श्रीमान् भवा ब्रह्मायुरायुर्भवा आयुरायुर्भवा अमाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रेणैवास्मै राष्ट्रमेव भवत्यात्मने होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रं प्रजा राष्ट्रं पशवो राष्ट्रं यच्छ्रेष्ठो भवति राष्ट्रेणैव राष्ट्रमवरुन्धे वसिष्ठः समानानां ग्रामकामाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रकोश जातानवरुन्धे ग्रामे बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः